अथ श्री हनुमद्भीम मध्वस्तुतिः। श्रीगुरुभ्यो नमः। हरि ओम। हनुमान् अंजनासूनु वायुपुत्रो महाबलः रामेष्टः फर्गुणः सखः पिङ्गाक्षो मितविक्रमः। हनुमान् अंजनासूनु वायुपुत्रो महाबलः रामेष्ठः फल्गुनः सखः पिङ्गाक्षो मितविक्रमः। उदतिक्रमणश्चैव सीतासन्देशहारकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। उदतिक्रमणश्चैव सीतासन्देशहारकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। मारुति पाण्डवो भीमो गदापाणिवृकोदरः कौन्तेयः कृष्णदयितो भीमसेनो महाबलः। मारुति पाण्डवो भीमो गदापाणिवृकोदरः कौन्तेयः कृष्णदयितो भीमसेनो महाबलः। जरासन्धान्तको वीरो दुःशासन विनाशकः पूर्णप्रज्ञो ज्ञानदाता मधोध्वस्तसुरागमः। जरासन्धान्तको वीरो दुःशासन विनाशकः पूर्णप्रज्ञो ज्ञानदाता मधोध्वस्तसुरागमः। तत्त्वज्ञो वैष्णवाचार्यो व्यासशिष्यो यतीश्वरः आनन्दतीर्थसन्नामा जितवादी जितेन्द्रियः। तत्त्वज्ञो वैष्णवाचार्यो व्यासशिष्यो यतीश्वरः आनन्दतीर्थसन्नामा जितवादी जितेन्द्रियः। आनन्दतीर्थसन्नामा एवं द्वादशकं जपेत् लभते वैष्णवीं भक्ति गुरुभक्तिसमन्विताम्। आनन्दतीर्थसन्नामा एवं द्वादशकं जपेत् लभते वैष्णवीं भक्तिं गुरुभक्तिसमन्वितान्। गुरुभक्तिसमन्वितान् गुरुभक्तिसमन्वितान् इति श्री हनुमद्भीम मध्वस्तुतिः समाप्ता। श्रीकृष्णार्पणमस्तु।